भवतां समेषामपि अद्यतनसद्यस्ककक्षायां हार्दं स्वागतमस्ति। सरस्वती वन्दना करोतु महोदय। अस्तु महोदय। जयते हि भगवती सुरभारती तव चरणौ प्रणमामः। नादतत्त्वमयी जय वागीश्वरी शरणं ते गच्छामः। त्वमसि शरणया त्रिभुवनधन्या सुरमुनि वन्दितव चरण नवरस मधुरा कविता मुखरा स्मितरुचिरु चिराभरण। क्षम्यतां महोदय, अहं पूर्वं न पठितवती, क्षम्यताम्। अस्तु, चिन्ता मास्तु। अग्रे अन्यः कश्चित् इतोपि सम्यक् पठितुं पठतु भवती। जय जय हे भगवती सुर भारती तव चरणों प्रणमामः। नादत्वमयि जय वागीश्वरी शरणं ते गच्छामः। जय जय हे भगवती भारती त्वमसि शरण्या त्रिभुवनधन्या त्वमसि शरण्या त्रिभुवनधन्या सुरमुनिवन्दितचरणा नवरस मधुरा कविता मुखरा नवरस मधुरा कविता मुखरा रुचिराभरणा। जय जय हे भगवती सुरभारती तव चरणों प्रणमामः। अस्तु महोदय। अस्तु, चलतु। अग्रे अपि पङ्क्तिः अस्ति न, एतस्यापि अहं तु एतदर्थं केवलं द्वयस्य कारयामि येन अधिकः समयः न भवेत्। तर्हि गतदिवसे किं किं पठितवन्तः स्मरणे अस्ति कस्यापि? गतकक्षायां वयं सोपसर्गाणां परस्मैपदी धातु आत्मनेपदी धातु पठितवन्तः। गतकक्षायां वयं लङ्लकाररूपाणि पठितवन्तः न। उपसर्गपूर्वकं तदेव भवति सोपसर्गाणां धातूनां परस्मैपदीनां धातूनां लङ्लकारस्य रूपाणि। यथा पठितवन्तः देवः नमति न, तर्हि तत्र अनमत् एव सामान्यप्रकारेण। यदि तत्रैव अव इति उपसर्गं योजयामः चेत् अवानमत् इति अभवत् न। प्रणमति तर्हि प्रा इति उपसर्गः भविष्यति चेत् प्राणमति इति भविष्यति न। एवमेव अत्र कीदृशं परिवर्तनं भविष्यति तत्सर्वम् अत्र वयं पठितवन्तः। तथैव आत्मनेपदीनां भवति तदा तु यथा प्रतिष्ठते तदा सामान्यप्रकारेण तिष्ठते इत्यस्य भवति अतिष्ठत। तिष्ठते इत्यस्य अतिष्ठत। तस्मिन् तकारमध्ये हलन्त न भवति। प्रा इति उपसर्गः अस्ति, अतः प्रा इति योजयित्वा दीर्घसन्धिः अभवत् प्रातिष्ठत इति। दानार्थे वयं चतुर्थी विभक्तेः पाठनं कृतवन्तः।
इतोपि पंचमी विभक्तेः अस्मत् युष्मद् रूपाणां कः कस्मात् बिभेति परं पूर्वं मन्ये एतावत् जातम् आसीत् न अथवा एतस्य अभ्यासः करणीयः आसीत् कृतवन्तः महोदय अस्तु तस्य अभ्यासः कृतवन्तः मन्ये परं पूर्वम् इत्यस्य एतत् न जातम् आसीत् न वाक्यानां यतोहि न उक्तवन्तः तर्हि अस्ति पुनः स्मारणार्थम् इतोपि अभ्यासार्थम् एतत् दत्तमस्ति भवन्तः एकः एकः कश्चित् वदेत् भवत्सु कः वक्तुमिच्छति हस्तम् उत्थापयेत् अहमेव वदामि किम् चलतु गीता महोदय भवती एव आरम्भं करोतु मन्दिरात् पूर्वं मार्गः अस्ति मन्दिरात् पूर्वं मार्गः अस्ति अस्तु उन्नति महोदय अहं शयनात् पूर्वं देवं स्मरामि शयनात् पूर्वं देवं स्मरामि शोभनम् अग्रे वदिष्यति इडामले मम गृहात् पूर्वं मन्दिरमस्ति गृहात् पूर्वं मन्दिरम् अस्ति गृहात् परं किम् अस्ति तर्हि गृहात् परमपि मन्दिरमस्ति वाह मम ग्रामे बहु मन्दिरमस्ति मन्दिरं न मन्दिराणि आम् मन्दिराणि सन्ति मन्दिराणि बहूनि मन्दिराणि सन्ति अस्तु अग्रे वदिष्यति आम् महोदय कः अस्ति अरुन्धति महोदय शनिवासरात् पूर्वं शुक्रवासरः अस्ति शनिवासरात् पूर्वं शुक्रवासरः अस्ति अस्तु गीता महोदय मासात् परं परीक्षा अस्ति मासात् परं परीक्षा अस्ति अस्तु चलतु अग्रे न वदिष्यन्ति चेत् अग्रे चलामः बहिः बहिः योगे अपि पंचमी विभक्तेः प्रयोगः भवति न यतोहि बहिः इत्युक्ते पृथक्करणं भवति यत्र पृथक्करणं भवति तत्र सर्वत्रापि पंचमी विभक्तेः प्रयोगः भवति तर्हि पृथक्करणत्वात् तत्र पंचमी तर्हि बहिः यदि एतत् उपपदं भवति यत्र उपपदविभक्तिः अस्ति बहिः उपपदं भवति तदा पंचमी विभक्तेः प्रयोगः भवति अपादाने पंचमी तर्हि ग्रामः बहिः विद्यालयः अस्ति किं भविष्यति ग्रामात् बहिः विद्यालयः अस्ति नगरं बहिः मन्दिरम् अस्ति नगरात् बहिः मन्दिरम् नगरात् बहिः मन्दिरमस्ति गृहं बहिः अजा चरति गृहात् चलतु तर्हि ज्ञातवन्तः मन्ये बहिः योगे न तर्हि बहिः योगे पंचमी विभक्तेः प्रयोगं कुर्वन्तु वाक्यं वदन्तु एकमेकम् गीता महोदय वदतु आं महोदय वित्तकोशात् बहिः गृहम् अस्ति वित्तकोशात् बहिः एव गृहमस्ति अस्तु बाजू में होता है महोदय बैंक एग्जैक्ट बाजू में कॉम्प्लेक्स में होता है ना बैंक बाजू में रेसिडेंस एरिया बाजू उक्तवती तदा मुम्बै जनानां स्मरणे आगतं तत्र अधिकाः वदन्ति बाजू यानी किं गुजराते अपि वदन्ति जो घर है अहं घर से निकलते सामने कॉम्प्लेक्स में ही है सब अस्तु गृहात् बहिः जनाः सन्ति गृहात् बहिः जनाः सन्ति अस्तु
अन्यः कः अस्ति? इडामले। आं महोदय मम प्रकोष्ठात् बहिः वाटिका वाटिका सन्ति? वाटिका वाटिका अस्ति। आम् कुमकुम महोदय स्वयमेव उक्त्वा स्वयमेव हसति एषा। रमा महोदय। आम्। मम गृहात् बहिः शीघ्रवृक्षः अस्ति। कः वृक्षः? शीघ्रः इत्युक्ते ड्रमस्टिक्। अस्तु। गृहात् बहिः। धापु चौधरी। आं महोदय गृहात् बहिः मूषकः अस्ति। अग्रे अन्तिमं वाक्यं वदिष्यति उन्नति महोदय। विद्यालयात् बहिः क्रीडाङ्गणम् अस्ति। अस्तु। आरभ्य। आरभ्य योगे अपि पंचमी विभक्तेः प्रयोगः भवति। यथा सोमवासरात् आरभ्य न गतमासात् आरभ्य गतवर्षात् आरभ्य न आरभ्य योगे पंचमी। मासः सप्ताहः वर्षः न दिवसः तर्हि दिवसात् मासात् वर्षात् पक्षात् एवमेव यस्मात् अस्ति तदा तत्र आरभ्य योगे पंचमी। यथा हिमालयात् आरभ्य कन्याकुमारीं यावत् भारतदेशः अस्ति। मार्गात् आरभ्य गृहं यावत् उद्यानं निर्मातु। अत्र यावत् इत्यस्य अपि प्रयोगः अस्ति न, इत्युक्ते पर्यन्तम्। तत्र द्वितीया विभक्तिः भवति न, यावत्। तर्हि एकमेकम् आरभ्य इति पदं योजयित्वा एकमेकं वाक्यं वदन्तु। मासात् आरभ्य संस्कृत कक्षा प्रचलति। मासात् आरभ्य संस्कृत कक्षा प्रचलति। रमा महोदय। श्रावणमासस्य मासात् आरभ्य तिरुपति मन्दिरे ब्रह्मोत्सवं चलति। श्रावणमासात् आरभ्य तिरुपति मन्दिरे ब्रह्मोत्सवः चलति। अस्तु। उन्नति रावल महोदय। 8वादनात् आरभ्य 9वादनपर्यन्त संस्कृतकक्षा भवति। शोभनम्, उत्तमं वाक्यं भवत्याः। श्वेता महोदय। मार्गात् आरभ्य गृहं यावत् उद्यानं निर्मातु न। अस्तु। अन्यः कश्चित् वदिष्यति अथवा अग्रे चलामि? धापु चौधरी। बुधवासरात् आरभ्य अहं सरस्वती वन्दनां करिष्यामि। गुरुवासरात् आरभ्य। अस्तु। अच्छा, बुधवासरात्। तर्हि समयेन आगच्छतु भवती। करोतु अग्रे सरस्वती वन्दनाम्। चलतु अग्रे। अन्यः कश्चित्? मैं बोलूं? वदतु। आश्विनमासात् आरभ्य पितृपक्षः चलति। पितृपक्षः चलति। द्वितीयं मैं बोलूं अत्र हिन्द्यां किमर्थम्? अहं वदामि एवं वदतु। क्षम्यताम्।
संस्कृते अशुद्धिर्भविष्यति तदा एव तु अहं शुद्धं करिष्यामि। हिन्द्यामेव वदिष्यन् तर्हि को लाभः? अत्र यदि दृष्ट्वा एव वाक्यं वक्तव्यं तर्हि तस्य तथा लाभः नास्ति। चलतु, चिन्ता मास्तु। अजन्ति स्त्रीलिङ्गशब्दानां चतुर्थी पञ्चमी विभक्तयोः स्वरूपपरिचयः। यथा छात्रा छात्रायै, शिक्षिका छात्रायै उपहारं ददाति, जनः अथवा युवकः वृद्धाभ्यां जलं ददाति, शिक्षकः छात्राभ्यः पुस्तकानि ददाति। अत्र पश्यन्तु, चतुर्थी विभक्त्यां कथं तत्र परिवर्तनं भवति स्त्रीलिङ्गे इति। यथा छात्रा छात्रायै छात्राभ्यां छात्राभ्यः, शिक्षिका शिक्षिकायै शिक्षिकाभ्यां शिक्षिकाभ्यः। प्रायः पठितवन्तः स्युः भवन्तः, तदेव पुनः स्मरणार्थम् अत्र अस्ति। गीता महोदय। महोदय, बालिका बालिकायै बालिकाभ्यां बालिकाभ्यः, महिला महिलायै महिलाभ्यां महिलाभ्यः, अध्यापिका अध्यापिकायै अध्यापिकाभ्यां अध्यापिकाभ्यः, गायिका गायिकायै गायिकाभ्यां गायिकाभ्यः, नायिका नायिकायै नायिकाभ्यां नायिकाभ्यः, पाचिका पाचिकायै पाचिकाभ्यां पाचिकाभ्यः, प्राचार्या प्राचार्यै प्राचार्याभ्यां प्राचार्याभ्यः, दरिद्र दरिद्रा दरिद्रायै दरिद्राभ्यां दरिद्राभ्यः, सेविका सेविकायै सेविकाभ्यां सेविकाभ्यः। तर्हि इदानीं वाक्यप्रयोगं कृत्वा वदिष्यामः न? यथा पिता अथवा अभिनेता नायिकायै उपहारं ददाति, अभिनेता नायिकाभ्याम् उपहारं ददाति, अभिनेता नायिकाभ्यः उपहारं ददाति। प्राचार्या न? प्राचार्या बालिका, प्राचार्या बालिकायै पुस्तकं ददाति, प्राचार्या बालिकाभ्यां पुस्तकं ददाति, प्राचार्या बालिकाभ्यः पुस्तकं ददाति। एवमेव भवन्तः भवत्यश्च परिवर्त्य वदन्तु एकम् एकं वाक्यम्। वदन्तु तर्हि। अहम् अध्यापिकायै पुस्तकं ददामि। तापु महोदय। अध्यापिका बालिकायै पुस्तकं ददाति। अध्यापिका बालिकायै पुस्तकं ददाति। अस्तु, अन्यः? जननी पुत्र्यै काफी ददाति, जननी पुत्रीभ्यां काफी ददाति, जननी पुत्रीभ्यः काफी ददाति। अस्तु, उन्नति महोदय। गृहिणी दरिद्रायै भोजनं ददाति, गृहिणी दरिद्राभ्यां भोजनं ददाति, गृहिणी दरिद्राभ्यः भोजनं ददाति। चलतु अग्रे चलामः।
जननी जनन्यै, जनन्यै जननीभ्यां जननीभ्यः। पुत्रः जनन्यै पुष्पगुच्छं ददाति, पुत्री जननीभ्यां पुष्पगुच्छं ददाति। अतिथिः जननीभ्यः वस्त्राणि ददाति, जनन्यै जननीभ्यां जननीभ्यः। देवी देव्यै देवीभ्यां देवीभ्यः। अत्र बहु किमपि क्लिष्टं नास्ति, सरलमेव अस्ति। प्रथमे यथा पश्यन्तु, जननी इत्यस्य एकवचने जनन्यै, अनन्तरं भ्यां योजयन्तु, भ्यः योजयन्तु। यथा भगिनी, तर्हि भगिन्यै भगिनीभ्यां, भगिनी तत्र भ्यां, भगिनीभ्यां भगिनीभ्यः, तर्हि भगिन्यै भगिनीभ्यां भगिनीभ्यः। एवमेव अत्र परिवर्तनं भविष्यति। एकस्य एकस्य वाक्यस्य भवन्तः परिवर्त्य वदन्तु। पुत्रे पुत्रीभ्यां पुत्रेभ्यः। वाक्यम् अहं पुत्रे शाटिकां ददामि। पुत्रीभ्यां अहं पुत्रीभ्यां शाटिकाभ्याम् आएगा महोदय। पुत्रीभ्याम् एकामेकां शाटिकां ददाति न, तर्हि तत्र समस्या नास्ति। अथवा द्विवचने वक्तुम् इच्छति चेत् शाटिके शाटिके ददामि। शाटिके अहं शाटिके ददामि। अहं पुत्रीभ्यः शाटिकाः ददामि। सम्यक्। अग्रे अन्यः श्वेता महोदय। अत्र मन्ये क्लिष्टता तु नास्ति कापि। वदन्तु क्रीडामले। महोदय। अहं मम जनन्यै उपाहनं ददामि। अहं जननीभ्याम् उपाहनं ददामि। अहं जननीभ्यः उपाहनं ददामि। केवलं दास्यति न उपहारस्वरूपेण अथवा अन्यदपि? किं महोदय? उपहारस्वरूपेण एव दास्यति, न केवलं क्रीत्वा, अथवा अस्य अर्थद्वयं भवति। दास्यामि महोदय। अस्तु, चलतु। अन्यः कश्चित् वदिष्यति? धापु महोदय, भवती वदतु। मालाम् अर्पयामि। भवती देव्यै मालाम् अर्पयति। अस्तु, शोभनम्। कुमकुमाद्याः लेखन्ये लिखामि न, लेखन्या लिखामि, तत्र तु भवति तृतीया साधनम् अस्ति न। कुमकुम महोदय। अद्य किञ्चित् मम स्वास्थ्यं मार्गे आगच्छन् आसं, तदा हस्ते व्रणं जातम्।
यद्भवति सीट् आसन्दः उपवेशनस्य तदेव उपरि कुर्वनासं सम्यक् प्रकारेण अलगत्। अतः अद्य किञ्चित् विलम्बः अभवत्, इतोपि एकं कार्यं कुर्वनासम्। अत्र पश्यन्तु, चतुर्थी विभक्तेः स्त्रीलिङ्गे कथं तत्र भवति। बालिकायै बालिकाभ्यां बालिकाभ्यः, जनन्यै जननीभ्यां जननीभ्यः। अत्र यदि स्त्रीलिङ्गे प्रश्न पृच्छामः तदा भवति कस्यै काभ्यां काभ्यः। तथैव सर्वनामपदे यदि दूरे भवति तदा तस्यै ताभ्यां ताभ्यः, समीपे एतस्यै एताभ्याम् एताभ्यः। इदानीम् आकारान्त स्त्रीलिङ्गस्य ईकारान्त स्त्रीलिङ्गस्य वाक्यप्रयोगः जातः। अधुना प्रश्नवाचकशब्दानाम् एकम् एकं वाक्यं वदन्तु, अनन्तरं वयम् अग्रे चलिष्यामः। तर्हि मीना महोदय। महोदय, एकः प्रश्नः अस्ति अत्र। किं चतुर्थी विभक्ति द्विवचने तथाश्च बहुवचने आकारान् स्त्रीलिङ्ग कृते तथाश्च इकारान् स्त्रीलिङ्ग कृते साक्षात् प्रातिपदिकस्य अन्तेभ्यां तथा वयं योजयामः, किन्तु अकारान्त पुल्लिङ्ग कृते तादृशं न भवति। रामाय रामाभ्यां रामेभ्यः। हाँ, तो स्त्रीलिङ्गाय एव अत्र अस्ति न, स्त्रीलिङ्गस्य वार्ता चलति, यतः अत्र भ्यः तत्र एभ्यः इति न। मम प्रश्नः अस्ति किमर्थं तत्र साक्षात् प्रातिपदिकस्य अन्ते नास्ति। साक्षात् तत्र नास्ति भ्यः भ्यां, तत्र सूत्रानुसारं भवति न। तत्र यथा सु ओजस् अम् औट्सस् टाभ्यां भिस् न, तु भिस् इत्यस्य प्रयोगे पुल्लिङ्गे भवति तदा भिः न इति। अनन्तरं तस्य परिवर्तनं भवति तदा ऐः न, बालकैः छात्रैः इत्यादिकं भवति। तथा च स्त्रीलिङ्गे भवति तदा बालिकाभिः इत्यादिकं। तत्र व्याकरणिकसूत्राणाम् उपयोगः भवति। यथा रामः इति यस्य व्युत्पत्तिं यदि कुर्मः तर्हि सु औजसम् औष्ठष्टाभ्यां भिस् गस्भ्यां भ्यस् गसोसां गियों सुप् एतेषां प्रत्ययेषु एतेषु प्रत्ययेषु तत्र सुप् प्रत्ययस्य प्रयोगः भवति न। अनन्तरं लोप इत्यादिकं कृत्वा न विसर्गः अवशिष्टः भवति प्रातिपदिकेषु, तदा रामः। यथा पठन्ति इति पठ धातोः अन्ते किमस्ति, अन्ति इति योजनं भवति न, किन्तु तत्र किमस्ति तिप् तस् झि, झि प्रत्ययः भवति बहुवचने। तर्हि झि प्रत्ययस्य झोन्तः इति सूत्रेण अन्त इति आदेशः भवति, अतः पठन्ति इति भवति। तो व्याकरणिक सूत्रां यदि पठिष्यामः यस्य व्युत्पत्ति इत्यादिकं तदा तत्र स्पष्टरूपेण उल्लेखः भवति किं कस्य सूत्रस्य अत्र उपयोगः भविष्यति न, बाधकसूत्रं किम्। अवगतवती वा न? आमाम् अवगतवती। तत्र सर्वेषां सूत्राणां बाधकसूत्राणि नाम सर्वेषां तु न, किन्तु केषाञ्चन सूत्राणां भवन्ति। तो तस्य स्थाने द्वितीयं किमपि सूत्रं भवति न, अतः तत्र परिवर्तनं भवति। यथा समासं यदि पठिष्यति तदा भवती पठिष्यति नपुंसकलिङ्ग अव्ययीभावश्च इति सूत्रद्वयम् अस्ति। एकं सूत्रम् अस्ति सम्भवतः 1, 4, 5 इति, तो तदस्ति एक सर्वप्रथमं अस्ति अव्ययीभावः इति संज्ञां करोति। द्वितीयं यत् सूत्रमस्ति तस्य नपुंसकत्वं प्रतिपादयति। तर्हि सूत्रसङ्ख्यानुसारेणैव ज्ञानं भवति यत् नपुंसकत्वं वदति अथवा तत्र संज्ञां करोति।
तो एवमेव अत्रापि सर्वत्रापि सूत्रानुसारम् अथवा यथा गणितशास्त्रे भवति न, यत् सिद्धं कर्तुम् इच्छन्ति तथानुगुणं तत्र कार्यं कर्तव्यम्। अब आपको बल्ब बनाना है तो बल्ब से संबंधित ही चीजें आपको चाहिए, ठीक, तो उसको आप ढूंढेंगे और बनाएंगे। भिन्नं किमपि तत्र न योजनीयम्। अतः ये एवमेव अत्र सूत्रेषु अपि भवति। धन्यवाद महोदय। विस्तृतरूपेण व्याकरणस्य उदाहरण विस्तृतरूपेण व्याकरणस्य अध्ययनं तु आवश्यकम् अग्रे। अतः व्याकरणं यदि जानन्ति तदा समस्या न भविष्यति। अन्यथा केवलं रूपस्मरणं कुर्वन्तु आरम्भिके काले, तथा यदि न इच्छन्ति चेत् न। नाम यदि नियमः अस्ति, कोऽपि वदेत् a+b का होल स्क्वायर a² + b² + 2ab किमर्थं भवति, अन्यत् किमर्थं न भवति, तो तत्र तु सिद्धं कृतवन्तः। न जानन्ति चेत् केवलम् एतावदेव स्मरणे भवेत् आरम्भिके काले न, तु तथैव अत्रापि अस्ति। आरम्भिके काले रूपाणां स्मरणम्, अनन्तरं यदि भवतां जिज्ञासा अस्ति न, अथवा अग्रे पठन्ति तथा, तदा विभिन्नेषु प्रकरणेषु एतेषां तत्र आगच्छति, कथं व्युत्पत्तिः भवति इति सर्वं तत्र लिखितं भवति। अस्तु। आं महोदय। तर्हि इदानीं स्त्रीलिङ्गस्य प्रश्नवाचकशब्दानां वयं त्रिषु वचनेषु वाक्यानि वदिष्यामः। यथा सः कस्यै उपायनं ददाति, मोहनः काभ्याम् उपहारं यच्छति, सीता काभ्यः वस्तूनि स्वीकरोति, न अत्र तु कस्मात् स्वीकरोति चेत् कस्मात् काभ्यः, हाँ हाँ, स्वीकरोति इति पंचमी, यथा न तत्र आगच्छति, कस्मात् आगच्छति तु तथा। सीता काभ्यः उपहारं ददाति। प्रायः दानार्थे चतुर्थी विभक्तेः भवति, अतः तस्य प्रयोगः अधिकः भवति। तर्हि कस्यै काभ्यां काभ्यः, एकम् एकं वाक्यं वदन्तु। गीता महोदय। आं महोदय। माता कस्यै लेखनीं ददाति, माता भगिन्यै लेखनीं ददाति। माता काभ्यां शाटिकां ददाति, माता भगिनीभ्यां शाटिकां ददाति। माता काभ्यः पुस्तकं ददाति, माता भगिनीभ्यः पुस्तकं ददाति। सम्यक्। अग्रे कः हस्तं स्थापितवान्? स्थापितवती अथवा धापू चौधरी। महोदय, पिता कस्यै आभूषणं ददाति, पिता काभ्याम् आभूषणं ददाति, पिता काभ्यः आभूषणं ददाति। उत्तरं किम्? पुत्रै पुत्रीभ्यां पुत्रीभ्यः न? अस्तु। रमा महोदय। अध्यापिका तस्यै पारितोषिकं ददाति। अध्यापिका काभ्याम् पारितोषिकं ददाति। अध्यापिका काभ्यः
पारितोषिकं ददाति। अस्तु। अग्रे अस्ति सर्वनामपदस्य प्रयोगः। तर्हि वयं सर्वनामपदस्य प्रयोगं कृत्वा वाक्यानि वदिष्यामः। यथा तस्यै ताभ्यां ताभ्यः। तर्हि इडामले वदिष्यति। महोदय महोदय किं तस्यै ताभ्यां ताभ्यः एतेषां पदानां प्रयोगः। आं महोदय जनकः तस्यै सपेक्षिकां ददाति जनकः ताभ्यः सपेक्षिकां ददाति जनकः ताभ्यः सपेक्षिकां ददाति। अस्तु। भवती बहुचपेटिकां प्राप्तवती यतः वदति एवं वाक्यं न? न महोदय ज्ञातवान् अहम् एवमेव ये वदन्ति न ते महोदय प्राप्तवन्तः। चलतु। एतस्यै एताभ्याम् एताभ्यः कश्चिदेकः वदेत् अनन्तरम् अग्रे चलिष्यामः। रङ्गा महोदय एतस्यै एताभ्याम् एताभ्यः। एतस्यै कौन्ते फलं ददाति एताभ्यां पौत्रीभ्यां आम्। पुस्तके ददाति एताभ्यः पौत्र्यः जलं ददाति। अस्तु। शोभनम्। सेजल मोदी महोदय भवत्यै भवतीभ्यां भवतीभ्यः। अथवा मीना महोदय। अहं भवत्यै पुष्पं ददामि अहं भवतीभ्यां पुष्पे ददामि अहं भवतीभ्यः पुष्पाणि ददामि। अस्तु। अग्रे वदिष्यति किं नाम कुमकुमाद्या झा। अहं भवत्यै पुस्तकं ददामि अहं भवतीभ्यां पुस्तके ददामि अहं भवतीभ्यः बहु पुस्तकानि ददामि। बहूनि पुस्तकानि। अस्तु। अत्र अग्रे चलामः। यदि स्त्रीलिंगे उकारान्तः ऊकारान्तः ऋकारान्तः भवति तदा किं भविष्यति? यथा तत्र पुल्लिंगे आसीत् तथैव अत्रापि भवति। परिवर्तनं नास्ति। यथा धेनु तत्र किम् आसीत्? भानु। भानवे भानुभ्यां भानुभ्यः। तथैव अत्रापि भवति। धेनवे धेनुभ्यां धेनुभ्यः। वधू इत्यस्य वध्वै वध्वै वधूभ्यां वधूभ्यः। स्वस्त्री यथा तत्र पित्रे भ्रात्रे इत्यादिकम् आसीत् तथैव अत्र भवति स्वस्रे। स्वस्रे स्वस्त्रिभ्यां स्वस्त्रिभ्यः। मातृ मात्रे मातृभ्यां मातृभ्यः। एवं किम् इत्यस्य कस्यैकाभ्यां काभ्यः पठितवन्तः एव। तर्हि एकमेकं वाक्यम् उकारान्तस्य ऋकारान्तस्य वदन्तु। गोपालः धेनवे तृणं ददाति द्विवचने बहुवचने च गोपालः धेनुभ्यां तृणं ददाति गोपालः धेनुभ्यः तृणं ददाति। अस्तु। अन्यः कश्चित्?
श्वेता महोदय। पति उपहारं ददाति। माता वधूभ्याम् उपहारं ददाति। माता वधूभ्याम् उपहारं ददाति। अस्तु, उन्नति रावल महोदय। उन्नति महोदय। ध्वनि न गच्छति मन्ये। कुमकुमाद्याजः। अहं श्वश्री वस्त्रं ददामि। अहं श्वश्रीभ्यां वस्त्रं ददामि। अहं श्वश्रीभ्यः वस्त्रं ददामि। इळामले। माता तस्यै उपहारं ददाति। माता काव्याम् उपहारं ददाति। माता काव्य उपहारं ददाति। तर्हि इळामला भविष्यति इळामलायै, इळामलाभ्याम्, इळामलाभ्य न किम् भवती एव सर्वं स्वीकरोतु। इळामलायै ददाति, इळामलाभ्यां ददाति न। अनन्तरम् इळामलाभ्य। आम्हाला शब्दाचा अर्थ क्या आहे? किम् अलग काउंट बेस अकाउंटलेस धन, धन रहितम किम नहीं, मतलब बहुत सारे जिसका कोई एंड नहीं है। काउंटलेस वदति अथवा काउंटलेस। आप साउथ के हैं? नॉर्थ के? इदम् इयम् अस्य पिता साउथ प्रेरितः, दक्षिण भारतीय प्रेरितः नामस्य स्थापितवान्। सः साउथ चलचित्रम् अधिकं पश्यति स्म। सुंदरः नाम है, कंप्लीटली डिफरेंट, सुना नहीं कभी। हाँ, नाम ऐसे ही रखे कि कोई सुना ही नहीं हो, ऐसे ही रखना चाहिए। चार लोग पूछें इसका मतलब क्या होगा। अहमपि यदा प्रथमवारं श्रुतवान् प्रायः कॉलेज का स्टूडेंट है सर। इळामलाय वदेत्। महोदय कॉलेज के स्टूडेंट अस्ति अथवा घर का स्टूडेंट अस्ति। चलति। कॉलेजे पठति, शाकमपि कर्तव्यम्। सम्यक्। भवत्याः स्मरणे अस्ति एकस्मिन् दिवसे शाकं कर्तयन्ती आसीत् इयं। संस्कृतमपि पठति, सर्वगुणसम्पन्नः महोदय। किमपि वक्तुम् इच्छति वा? महोदय आपने सबको बता दिया। अहं किम् उक्तवान्? सर्वे पश्यन्तु, सर्वे वदन्ति। अहं तु कस्यै अपि किमपि न उक्तवान्। यथा कक्षायाः परं तथा समयः न भवति। केवलं गीता महोदय यदा कदा सन्देशं प्रेषयति तया साकं भवति, अथवा एवमेव द्वित्राः सन्ति, अन्यथा समयः एव न भवति। तर्हि कथं? चल, चतुर्थी विभक्ति अस्मद् रूपं कथं चलति, युष्मद् रूपं कथं चलति। अस्मद् रूपेषु तत्र चतुर्थी विभक्तौ भवति मह्यम् आवाभ्याम् अस्मभ्यम्। यथा तत्र रुच धातोः प्रयोगः भवति रुच्यर्थाणां प्रीयमाणः। तर्हि मह्यं रसगोलकं रोचते, आवाभ्यां रसगोलकं रोचते, अस्मभ्यं रसगोलकं रोचते न।
ज्ञातवन्तः मह्यम् आवाभ्याम् अस्मभ्यम् अस्य रूपं भिन्नं प्रकारेण चलति। अतः एक वारद्वयम् उच्चारयन्तु भवन्तः। मह्यम् आवाभ्याम् अस्मभ्यम्। मह्यम आवाभ्याम अस्मभ्यम। मह्यम् आवाभ्याम् अस्मभ्यम्। मह्यम आवाभ्याम अस्मभ्यम। तर्हि एकमेकम् इदानीं एकस्य वाक्यस्य वाक्यप्रयोगं कुर्वन्तु। भवद्भ्यः किं किं रोचते इति वदन्तु न। यथा मह्यं रसगोलकं रोचते। इतोपि किं रोचते? मह्यम संस्कृत सुभाषितं रोचते। आवाभ्याम संस्कृत सुभाषितं रोचते। अस्मभ्यम संस्कृत सुभाषितं रोचते। अस्तु। कुमकुम महोदय। मह्यं दही रोचते। दधि दही रोचते। दधि। दही। अन्ये मीना महोदय। महोदय यदि किमस्ति कक्षा प्रचलति तत्र बहवः छात्राः किमस्ति नोटि तादृशं बहु किं कोलाहलं करोति वा तादृशं करोति तर्हि किं वदति अस्मभ्यं नमः। अस्मभ्यं नमः नमः योगे चतुर्थी नमः। आम् आम् आम्। अस्मभ्यं नमः। अस्तु शोभनम्। नमः स्वस्ति स्वाहा स्वधा अलम वषट् न। क्रुध्यति द्रुह्यति असूयति ईर्ष्यति इत्यादिकं चलतु। अन्यः कश्चित्? मह्यं कुण्डलिका रोचते। चूर्णकुण्डलिका कुण्डलिका अथवा चूर्णकुण्डलिका किम् उक्तवती महोदय? कुण्डलिका इत्युक्ते जाङ्घ्रि इति मधुरं मधुरं। न न तत् कुण्डलिका अहं चिन्तितवान् चूर्णकुण्डलिका इति। यथा येषां पार्श्वे दन्ताः न भवन्ति यथा मम मातामही आसीत् अथवा मातामह्याः माता नाम मम मातुः मातामही या आसीत् सा लाई भवति खलु तस्य चूर्णं खादति स्म। अस्माकं ग्रामे वदन्ति भुपनी न। तस्य चूर्णं कृत्वा कुण्डलिका इत्युक्ते जाङ्घ्रि जाङ्घ्रि इति कुण्डलिका ज्ञातवान्। अस्माकं स्थाने वदन्ति जलेबी। जिलेबी भिन्नमस्ति। एतद् पक्वम् इदं भिन्न भिन्न रूपम् अस्ति। अच्छा कुण्डलिका तत्र भिन्न प्रकारेण भवति किम्? आमां भिन्न प्रकारेण भिन्न वस्तूनि उपयुज्य तद् उरटाल् मध्ये कुर्वन्ति। जलेबी मैदा फ्लोर्। अस्तु तर्हि यदि आगच्छामि यदा कदा बेङ्गलूरु नगरे वसति न भवती? आमां मधुरै नगरे वसामि। भवान् यदा कदा आगच्छति चेत् अहं निश्चयेन पक्वं कृत्वा। आगमनं तु आसीत् किन्तु समयाभावात् न गतवान्। इदानीमेव तत्र उडुपी नगरे आसीत् सम्मेलनं किन्तु तत्र न गतवान्। बेङ्गलूरु नगरात् एव साक्षात्। दक्षिण तमिळ्नाडु मध्ये मधुरा इति उत्तरभारते। मधुरा भिन्नं मधुरै भिन्नं। मथुरा न तत्र उडुपी मध्ये अस्ति न मदुरै तः समीपे। चेन्नै तमिळ्नाडु। आम् मधुरं मधुरै न रोचते अथवा मधुरं रोचते। तत्र मधुरै मीनाक्षी माता पूर्वं राज्ये पालितवती। चलतु। शिक्षिकायाः शिक्षिकाभ्यां शिक्षिकाभ्यः पंचमी विभक्तौ तत्र भवति।
बालिका बालिकाभ्यां बालिकाभ्यः न महिला वदन्तु परिवर्त्य महिला महिलाभ्यः केवलं भवन्तः केवलम् एकवचने द्विवचने बहुवचने वदन्ति प्रातिपदिकं न छात्रा अध्यापिका गायिका अरुंधति महोदय नायिका नायिकायाः नायिकाभ्यां नायिकाभ्यः रंगा महोदय प्रिया प्रियायाः प्रियाभ्यां प्रियाभ्यः पाचिका वदिष्यति मीना महोदय पाचिकायाः पाचिकाभ्यां पाचिकाभ्यः लेखिका उन्नति महोदय लेखिकायाः लेखिकाभ्यां लेखिकाभ्यः अस्य प्रयोगं कृत्वा अग्रे लेखनी लेखन्याः लेखनी लेखनी लेखनीभ्यां लेखनी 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 लेखन्यः लेखनीभ्यः लेखन्याः लेखनीभ्यां लेखनीभ्यः लेखन्याः मसी पतति लेखनीभ्यां मसी पतति लेखनीभ्यः मसी पतति न एवमेव स्रवति अपि चलति न महोदय आमां स्रवति अपि कर्तुं शक्नुमः श्रवणं भवति न अतः स्रवति अपि एवमेव ईकारान्ते स्त्रीलिङ्गेऽपि तथैव भवति अत्र मन्ये श्वः एतस्य आरम्भं करिष्यामः इतः यतोहि किञ्चित् भिन्नः विषयः अस्ति यावत् वदिष्यामि तावत् समयः अधिकः भविष्यति अग्रे चिन्तयन्नस्मि यत्र केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रथमा दीक्षा द्वितीया दीक्षा या अस्ति तस्यानुसारम् एकवारं पाठनं भवेत् ये पठितुम् इच्छन्ति पठितुं शक्नुवन्ति तर्हि शान्तिमन्त्रम् उक्त्वा विरमामः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखमाप्नुयात् ॐ शान्ति शान्ति शान्तिः धन्यवादः पुनर्मिलामः नमो नमः तस्यापि कोऽपि प्रश्नः नमो नमः महोदय किम् अधुना एतत् समाप्तं भवेत् अनन्तरं किमस्ति अहं समयमेव न प्राप्नोमि अधिकं मम इच्छा तु बहु किमपि पाठयितुं भवति अद्य तु उपस्थितिमेव न स्वीकृतवान् धन्यवादः महोदय तर्हि श्वः